ॐ हरिः ॐ श्रीगुरुभ्यो नमः। शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधासहायमधिसुन्दरमन्दहासं वातालये शमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ द्विषष्टितमं दशकम् इन्द्रयागविघातवर्णनम्। कदाचित् गोपालान् विहितमघसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुद्ध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छः को वायं जनक भवतामुद्यम इति। अभाषे नन्दस्त्वां सुतननु विधेयो मघवतः मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तन्निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवाहि पशवः इति श्रुत्वा वाचं पितुरैभवानागसरसं धिके तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय तदते इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाननुधरनि देवाः क्षितितले ततस्तेऽप्याराध्या इति जगदि तत्त्वं निजजनान् भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुर्चैः क्षितिभृते व्यधुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादश्चैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैनन्तान् किमिह विदधन् मे निगदितं गिरीन्द्रो नन्वेषस्व बलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्ता नित्युक्ता जगुर्षिरखिला गोकुलजुषक परिप्रीता यातः खलु भवतु पेता व्रजजुषः व्रजै यावत्तावन्निजमघविभङ्गन् निशमयन् भवन्तं जानन्नप्यधिक रजसा क्रान्तहृदयः न सेहे देवेन्द्रस्त्वदु परचितात् मोह्नतिरपि मनुष्यत्वं यातो मधुपितपि देवेष्वविनयम् विधत्ते चेन्नष्टस्त्रिदश सदसाङ्कोऽपि महिमां ततश्चध्वं शिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिलमघमादुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि
प्रहिन्हिन्वन् बिभ्राणकुलिशमयमभ्रेब् कमनः प्रतस्थेन्यैरन्तर्दहनमरुतात्यैर्विकसितः भवन्माया त्रिभुवनपते मोहयतिकम् सुरेन्द्रः क्रुद्धश्चेद्विजकरुणया शैलकृपयाप्यनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो खिन्नायातो गिरिभिः इति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुतमुरवैरिन्मम गतान् इति श्रीमन्नारायणीये इन्द्रयागविघातवर्णनं नाम द्विषष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रिषष्टितमं दशकं गोवर्धनोद्धारणवर्णनम् ददृशिरे किल तत्क्षणमक्षतस्तनितजृम्भितकम्पितदिक्तटाः सुषमया भवदङ्गतुलाङ्गताः व्रजपदोपरिवारिधरास्त्वया विपुलकरकमिश्रैस्तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजित शृण्वन् मा बिभीतेत्यभाणीः कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुकूपानधस्तात् उपनिदधत्ता हस्तपद्मेन शैलम् भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनुरेकहस्तेन कण्डूयति सति पशुपालास्तोषं महिषान्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहि तन्धरते चिरं किमिदमद्भुतमित्रबलन्विति त्वदवलोकिभिराकथि गोपकैः अहहद्राष्ट्र्यममुष्यवटो गिरिं व्यथितबाहुरसावरोपयेत् इति हरिस्त्वयि बद्धर्विगर्हणः दिवससम्पतकमुग्रमवर्षयत् अचलति त्वयि देवपदात् पदं गलित सर्वजले च गणोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधिः समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहित भूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षिथिधरोद्धरणे तव कश्रमः इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय माङ्गदात् इति श्रीमन्नारायणीये गोवर्धनोद्धारणवर्णनं नाम
त्रिषष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुष्षष्टितमं दशकं गोविन्दपट्टाभिषेकवर्णनम्। आलोक्य शैलोद्धरणातिरूपं प्रभावमुच्चैस्तव कोपलोकाः विश्वेश्वरन् त्वामभिमत्य विश्वे नन्दं भजच्चातकमन्वपृच्छन्। गर्गोदितो निर्गदितो निजाय वर्गाय तानेन तव प्रभावः पूर्वाधिकस्त्वय्यनुराग येषाम् ऐधिष्ठतावत् बहुमान भारः ततोऽवमानोदित तत्त्वबोधः सुराधिराजः सख दिव्यगव्या उपेत्य तुष्टावसन्नष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौनिना ते स्नेहस्नुतस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्जते ऐरावतोपाहृतदिव्यगङ्गापादोभिरिन्द्रोऽपि च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति कोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेते भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमा नेतुमकाः पुरीं त्वं तावारुणीं कारणमर्त्यरूपः ससम्भ्रमन् तेन जना जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपाकतस्तक्षणमात्मगेहं पिता वदत्तच्चिरितन्निजेभ्यः हरिं विरिञ्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदी स्फुरत्परानन्द रसप्रवाह प्रपूर्ण कैवल्यमहापयोधौ चिरन्निमग्नः खलु कोप सङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते करपदरवदे तन्देव कुत्रावतारे निजपदमनवाप्यन् दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः इति श्रीमन्नारायणीये गोविन्दपट्टाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चषष्टितमं दशकं गोपीसमागमनवर्णनम्। गोपीजनाय कथितन्नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरलिकाय यमुनावनान्ते सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तरालम् त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः सर्वौ विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयिकान्ततनो समेता काश्चिन्निजाङ्गपरिभूषणमादधानाः
वेणुप्रणादमुपकर्ण्य कृतार्थभूषाः त्वामागता ननु तथैव विभूषिताभ्यः ता एव संरुचिरे तव लोचनाय हारन्नितम्बभुवि काचन धारयन्ती काञ्ची च कण्ठभुवि देव समागता त्वाम् हारित्वमात्मजघनस्य मुकुन्द तुभ्यम् व्यक्तं बभाष इव मुग्धमुखी विशेषात् काचित्कुचे पुनरसज्जितकञ्चुलीका व्यामोहतः परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयाति भारराज्याभिषेकविधये कलशीधरेव काश्चित् गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढौ विभाव्य देहौ विधूय परचित्सुखरूपमेकम् त्वामाविशन् परमिमाननुधन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यः नार्यो गताः परमहंसगतिं क्षणेन तन्त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुदीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्द्रवदनः करुणावलोकी निस्सीमकान्तिजलधिस्त्वमेक्ष्यमाणः विश्वैकहृद्यहर मे पवनेश रोगान् इति श्रीमन्नारायणीये गोपीसमागमनवर्णनं नाम पञ्चषष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षट्षष्टितमं दशकं गोपीजनाह्लादनवर्णनम् उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितौ विद्धातुं कृतमतिरपिता जगाथ वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगिथ कुलवधूधर्मम् धर्मं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मेणीदृशः परन्दीनाः मामा करुणा सिन्धो परित्यजेत्यतिचिरौ विलेपुस्ताः तासां रुदितैर्लपितैः करुणाङ्कुलमानसो मुरारे त्वम् ताभिः समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत्सुन्दरयमुनातटान्तवीथीषु गोपीजनोत्तरीयैः आपादितसंस्तरोऽन्यशीधदस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुलीचकृषे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवशः स्वान्तानां कान्तसुभ्रुवामदधाः कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजम् नन्दसुतत्वां त्रिजगत्सुन्दरमुपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः
शृङ्गारमयश्च सङ्गमे हि त्वम् नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोधरसाधुपरीरम्बलोलुपात्मानम् आराधये भवन्तम् पवनपुराधीश शमय सकलगदान् इति श्रीमन्नारायणीये गोपीजनाह्लादनवर्णनं नाम षट्षष्टितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तषष्टितमं दशकं भगवतस्तिरोधानादिवर्णनम् स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्ष्यः निलीयते सौमयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधान् तावद जातगर्वा अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरम् तया सह स्वैरविहारकारी तिरोहिते त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमाकुर्भगवन्नपारम् आचूतः चम्पककर्णिकार आमल्लिके मालति बालवल्यः किंवीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवणा विजेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेद्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्ता ददृशुश्च राधा ततः समन्ता विपिने समन्तात् तमोवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृशं विलेपुश्च जगुर्गुणांस्ते तथा यथा सङ्कुलमानसानां प्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वावीक्ष्य तन्व्यः सहसा ददानि किं न चक्रुः प्रमदातिभारात् सत्वं गदात् पालय मारुतेश इति श्रीमन्नारायणीये भगवतस्तिरोधानादिवर्णनं नाम सप्तषष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टषष्टितमं दशकं भगवत्समागमा गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्णा गोपिकां जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजे क्षणा अमृतधारया कृष्णा सम्प्लुता इव स्तिमिततां ददुः कृष्णा त्वत्पुरोगताः
तदनु काचन कृष्णा त्वत्कराम्बुजं सपदि गृह्णति कृष्णा निर्विशङ्कितम् घनपयोधरे कृष्णा सन्निधाय सा पुलकसंवृता कृष्णा तस्तुषी चिरम् तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतम् प्रतिनिरुन्धतीव कृष्णा अतिहर्षुला अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे निदधति गदा कृष्णा पूर्णकामताम् विकरुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुलैः कृष्णा वल्लवी जनैः सममुपागतो कृष्णा यामुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने गुसृणुभासुरे कृष्णा पर्यशोभताः कतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदयाः कृष्णा केचिदाश्रिते कतिचिदीदृशा कृष्णा मादृशेष्वपि अभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका राधे नैव शङ्क्यताम् कठिनता मयि राधे प्रेम कातरे मयि तु चेतसो राधे वो निवृत्तये कृतमिदं मयेति राधे ऊचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे मीदृशो मम तदिह रम्यतां राधे रम्ययामिनि तदिह रम्यतां राधेय रम्ययामिनिषु अनुपरोधति अनुपरोधमिति राधे आलपो विभो इति गिराधिकं कृष्णामोदमेदुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुको कृष्णा रासखेलने गुरुपुरीपते कृष्णा पाहि मां गदात् इति श्रीमन्नारायणीये गोपीनां भगवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनसप्ततितमं दशकं रासक्रीडावर्णनम् केशपाशधृतपिञ्छिका विदति सञ्चलन्मकरकुण्डलम् हारजालवनमालिका ललितमङ्गरागघनसौरभम् पीतचेलधृतकाञ्चिकाञ्चितमुदञ्चदंशुमणिनूपुरम् रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले कण्डलोलमणिकुण्डले युवतिमण्डले थपरिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरारमणसञ्चरन् मञ्जुलान्तदनुरासकेलिमयि कञ्चनाभसमुपादधाः वासुदेव तव भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदा गदितमाकलय्य कुतुकाकुला वेषभूषणविलासपेशलविलासिनी शतसमावृता
नाकतो युगपदागता वियति वेगतोऽथ सुरमण्डली वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृततालमेलनमनोहरम् पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् स्पर्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेऽथ ललिताङ्गहारमणिभूषणे सहमनेन कृतपुष्पवर्षमलमुन्मिषति विशदाङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम् स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिभारमुकुलेक्षणा काचिदाचलितकुन्तला नवपटीरसारघनसौरभम् वञ्चनेन तव सञ्चुचुम्बभुजमञ्जितोरुपुलकाङ्कुरा कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्पितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य तथुरङ्गनाः किमुन सम्मदोन्मददशान्तरम् गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्मसम्मदरसाकुला सदसि केवलं न ऋतुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकन्दिविविलम्बितं किमपरं ब्रुवे मोदसीं निभुवनौ विलाप्य विहृतिं समाप्य च ततो विभो केलिसंवृदतनिर्मलाङ्गनवघर्मलेश सुभगात्मनाम् मन्मथा सघनचेतसां पशुपयोषितां सुकृतचोदितः तावदाकलितमूर्तिरादधितमारवीरपरमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीश ननु सूरजापयसि चारुनाम विहृतिव्यथाः काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सोनसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनीरितिः यामिनीषु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवङ्कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीय रूपकमनीय कृष्ण परिपाहि माम् इति श्रीमन्नारायणीये रासक्रीडावर्णनं नाम एकोनसप्ततितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्ततितमं दशकं सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं वृषभासुरवधवर्णनं च इति त्वयि रसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिका कमितुरम्बिका कानने सामेत्य भवता समन्निशि निषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसीत्
व्रजपमुग्रनागस्तदा समुन्मुखमतोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजान्तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचित् पाकसन्तैकमाव्यथुर्वास वाकसम् भवत्पदसमर्पणादमलतां गतोऽस्मीत्यसौ स्तुवन्निजपतय्ययौ व्रजपतं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहार धनदानुगः सखिल शङ्खचूडो बलाः अधिद्रुतमनुद्रुतस्त्वमदमुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या तदाह दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाममृतपारणादायिनं विचिन्त्य किमु नालपन् विकरतापिता गोपिकाः भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपद दृष्टिरदृष्टः निष्ठुराकृतिरपष्टुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोध जगदी धृतिहारी मूर्तिमेष विकृतिं प्रदधानः पङ्क्तिमाशु परिघूर्ण्य पशूनां छन्दसान्निधिमवाप भवन्तं तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्यरभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्नमदयः सुरलोकं चित्रमध्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेदसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्ष विभेति इत्थमातहसितैः सह गोपैः गेहगस्त्वमववाद पुरेश इति श्रीमन्नारायणीये सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं वृषभासुरवधवर्णनं चेति सप्ततितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अत एकसप्ततितमं दशकं केशीवधवर्णनं व्योमासुरवधवर्णनं च यत्नेषु सर्वेष्वपि नावकेशी केशी सभोजेषि दुरिष्टबन्धुः त्वां सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाचि रूपः गन्धर्वतामेक्ष गतोऽपि रुक्षैः नादैः समुद्वेशित सर्वलोकः भवद्विलोकावधिगोपवाटीं प्रमद्य पापः पुनरापतत्वां ताक्ष्याद्विदाङ्घ्रे स्तवताक्ष्य एषः चिक्षेपवक्षो भुवि नामपादं भृगोः पदाघातगथान्निशम्य त्वेनापि शक्यं ददितीव मोहात् प्रवञ्चयन्नस्य खुराञ्चलन्त्राक्
अमुञ्च चिक्षेपित दूरदूरम् सम्मोक्षितोऽपि यतिमूर्छितेन क्रोधाश्मनाघातितुमातृतस्त्वाम् त्वौवाकदण्डे कृतधीश्च वाहात् अण्डन्यधास्तस्य मुखे तदानीम् तद्वृद्धिरुद्धश्वसनो गथासुः सप्ती भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशोऽसुराणाम् प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयम् कंसायते शौरि सुततत्त्वमुक्त्वा तन्दत्वधोत्कं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कथाभिगोपैः सककाननान्ते निलायन क्रीडनलोलुपन् त्वाम् मयात्मजः प्राप दुरन्तमायक व्यामोभिधो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु घृत्वा पितधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवौ विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्छामतुलाौ व्रजस्य पदे पदे नूतन यन्न सीमां परात्मरूपिन् पवनेश पायाः इति श्रीमन्नारायणीये केशीवधवर्णनम् व्योमासुरवधवर्णनं चेति एकसप्ततितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ द्विसप्ततितमं दशकम् अक्रूरस्य गोकुलयात्रावर्णनम् कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयः सहिकान्तिनेयम् आहूय कार्मुकमकच्चलतो भवन्तम् आनेतुमेन महितोत हि नाथशायिन् अक्रूर एष भवतङ्घ्रि परश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं भवार सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेतशतगीतकदिं पुमांसं प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किंवक्ष्यते स खलु मां क्वनुवीक्षितः स्यात् इत्तन्निनाय स भवन्मयमेव मार्गम् भूय क्रमादभिविशन् भवतं कृपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्नैव लग्नैव प्रमोहे किंकिन्दशान्तरमवापन पङ्कजाक्ष पश्यन्नवन्तत भवद्विहृतिस्थलानि पांशुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदाभिजाताः एवं तु भक्तितरला विरलाः परात्मन्
सायं सगो भवनानि भवच्चरित्र गीतामृत प्रसृत कर्णरसरायनानि पश्यन् प्रमोद सरिदेव किलोह्यमानः गच्छन् भवद्भवन सन्निधिमन्वयासीत् तावद्धदर्श बहुदोह विलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्त ब्रह्मानुभूतिरससिन्धुमिवोत्वमन्तम् सायन्तनाप्लव विशेष विविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवान् ददर्श दूरात्रताः समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रहृह्य सपलोऽथ गृहन्निनेत नन्देन साकममिताथव्रमर्चयित्वा तय्यादवन्तदुदितान् निशमय्य वार्ताम् गोपेषु भूपतिनितेश कथान् निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु वैत्रविन्दे धूर्तो विलम्बत इति प्रमताभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः इति श्रीमन्नारायणीये अक्रूरस्य गोकुलयात्रावर्णनं नाम द्विसप्ततितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिसप्तितमं दशकम् भगवतो मधुरानुप्रस्थानवर्णनम् निशमयत वाथयानवार्तां वृषमार्ताः पशुपालबालिकास्ताः किमिदं कथं वितार्तीमाः समवेताः परिदेवितान्यकुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्तामस्मान् विसृजेदनन्यनाथाः बत नः किमु दैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरन्नितम्बिनीनां शमयिष्वन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिर्वाह भविता साधुमैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसितावधूरकार्षीः सविषादभरं सयाञ्च मुच्चैः अतिदूरौ वनिताभीक्ष्यमानः मृदुतदिशे पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमातृमृगौ विशन्न वृक्षम् समतीतो यमुनातटीमयासीः नियमाय निमज्जवारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदौ विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेषु निमज्ज पुण्यशाली पुरुषं त्वां परमभुजङ्गभोगे
अरिकम्बुगदाम्बुजैः स्फुरन्तम् सुरसिद्धौघापरितमालुलोके सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धो अनुवृत्त्या पुलकावृतो ययौ त्वाम् किमुशीर्तलिमा महाञ्जले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धम् रथवासी पवनेश पाहि मां त्वाम् इति श्रीमन्नारायणीये भगवतो मथुराप्रस्थानवर्णनं नाम त्रिसप्तितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुस्सप्ततितमं दशकं भगवतो मथुरापुरी प्रवेशवर्णनम् सम्प्राप्तो मथुरादिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिधृतौ व्यालोककौतूहलस्त्रीपुंसोऽद्यदगन्यपुण्यनिगलैराकृष्य मानोनु किम् त्वत्पादद्युतिवत्सरागसुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्त्वा विलसत्पयोधरुचो लोलाभवद्दृष्टिवत् हारिण्यस्त्वदूरः स्थलीवदयिते मन्दस्मितप्रौढीवद् नैर्मल्योल्लसिताः कचौघरुचिवद् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षोद्भुतव्योलोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसने याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृता सोऽप्याप पुण्याङ्गतिं भूयो वायकमेकमायतमतिं तोषेण वेशोचितम् दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनाम् मालाभिस्तपकैस्तवैरपि पुनर्मालाकृता मानितः भक्तिं तेन वृतान् देति श्रितफराल्लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनं पति पुनर्दृष्ट्वाङ्गरोगेतया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृदि चित्तस्थां मृजदता मतप्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयास्तावज्जगत्सुन्दरीम् तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित्तदते स्म शक्त्यनुगणान् ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बतः यतोऽद्य विपुला मातिव्रजामि प्रभो एष्यामीति विमुक्तयापि भगवान् नालेपदाश्र्यातया दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमित
त्वदागममः हर्षोल्लदेवकी वक्षोजः प्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसा नु पुरुषैर्दूरेण दत्तान्तरः सग्र्विर्भूषितमर्चितौ वरधनुर्मामेति वादात् पुरः प्रागृह्णः समरोपयः किल समाक्राक्षीर भाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भभूतोऽप्यपोपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंस्यापि च वेपतुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्याहत रक्षिपूरुषवरे रुत्कुलितो भूत्वया शिष्टैर्दुष्टजनैश्च प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदौ वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनात् वाते संरक्ष माम् इति श्रीमन्नारायणीये भगवतो मथुरापुरी परवेशवर्णनं नाम चतुस्सप्ततितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चसप्ततितमं दशकं कंसवधवर्णनम्। प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्ख्ये राज्ञां च मञ्चान् अभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेशः रङ्गद्वारङ्गतो भूः कुपितकुबलया पीडनागावलीढम् पापिष्ठापेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोदादकिकरजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोऽथ गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयथास्त्वञ्चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडन्नापात्य भूमौ पुनरपि पततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेदि गृह्णानन्दन्तमंसे युतमथ हलिनारङ्गमङ्गाविशन्तम् त्वां मङ्गल्याङ्गभङ्गीरभसकृतमनोलोचना वीक्ष्य लोकाः हंहो धन्यो हि नन्दो नहि पशुपालाङ्गना नो यशोदा
नो नो धन्ये क्षणास्मस्त्रिजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्द सान्द्र प्रकाशम् गोपेषु त्वव्यलासी न खलु बहुजनैस्तावदा वेदितो भूः दृष्ट्वा तत्त्वान्तदेदं प्रथममुपगते पुण्यकाले जनौखाः पूर्णानन्दा विपापा सरसमपि जगुस्त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु नृपकिरा मुष्टिको मुष्टिशाली त्वां रामं चापि पेदे छड छडिति मिथो मुष्टि पातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्यासतान् तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् हाधिः कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरन्तं विगलदसुं पोथयामासिथोर्व्याम् पिष्टो भून्मुष्टिकोऽपि द्रुतमतः हलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यङ्खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तु व्याप्तमूर्तेस्तव च समशिषद् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्येतदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सफेजे सायुज्यन् त्वद्वथोत्था परमपरमियौ वासना कालनेमेः तद्भ्रातृनष्टपिष्ट्वा द्रुतमथ पितरौ सन्नमन्नुग्रसेनम् कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोत्थवममर गुरोराप्तनीतिं सखायम् लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् इति श्रीमन्नारायणीये कंसवधवर्णनं नाम पञ्चसप्ततितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षट्सप्ततितमं दशकम् उद्धवदूत्यवर्णनम् गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रन्नष्टय्यमनिलयनादाकृतन् दक्षिणार्थम् दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यम् स्मृत्वा पशुपसुदृशः प्रेम भारः प्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवन्तम्
किञ्जामुष्मै परमसुहृदे भक्तवर्याय तासाम् भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रथिमपि शूनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहु बहुसरमयामासनन्दै यशोदाम् प्रातर्दृष्ट्वा मणिमयं रथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरन् त्यक्तकार्याः समीयुः दृष्ट्वा चैनन् त्वदुपमलसद्वेषभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदा वाचमुचुः सौजन्यादीन् निज परपितामप्यलौ विस्मरन्त्यः श्रीमन् किन्त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हाहरे नाथपायाः आश्लेषाणामृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहक वचसा विस्मरेत् कान्तकावा रासक्रीडा लुलितललितौ विश्लथत्केशपाशम् मन्थोद्भिन्न श्रमजलकणल्लौभनीयन् त्वदङ्गम् कारुण्याब्धे सुकृतपि समालिङ्गितुन् दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम् त्वद्वार्तैव प्रसरथिमिथः सैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहततिगौ विस्मयादुत्थवोऽयम् राधायामे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थौ वादैररमयदयन् त्वत्प्रियामुत्पलाक्षीम् एष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यात् इति तव गिरा सोकरो निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौखैः किमिह तपसा गोपिकाभ्यो नमोऽस्तुः इत्यानन्दाकुलमुपगतं गोकुलादुत्थवन्तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयौखात् इति श्रीमन्नारायणीये उद्धवदूत्यवर्णनं नाम षट्सप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।